तत्रानन्तस्वान्तवेदान्तिसिंहे मुख्यव्याख्यानिस्वने जृम्भमाणे सद्यो माद्यद्वादिदन्तीन्द्रभीमे भेजे क्षोभोमायि गोमायुयूथैः सम्भूयामी चोळजद्वीपिपुर्योः पार्श्वे पापामन्त्रयामासुरुग्राः सासूया भूभूषणे वायुदेवे मूढा यद्वद्धार्तराष्ट्रान्तिके प्राक् सन्मात्सर्यं बद्धुमूचे शुभानां वाचालोलं कोऽपि गांधारकस्य मध्ये तेषां नीचनीत्या समानो वाचालोलं कोऽपि गांधारकस्य एकं तत्त्वं वष्टिमायामयीयं वाक्यैः प्राच्यैरप्यवाच्यं विधत्ते पूर्वापूर्वा हन्तदौर्घट्यभूषा चित्रं चित्रं दर्शनाचार्यनीतिः मर्त्या मर्त्या मर्त्य विद्विट्पुरोगं विश्वं दृश्यं विप्रचण्डालपूर्वं भेदापेतं भेदि मानैः समानैः साधीयः कः साधयेत्तामलब्ध्वा सत्यं सत्यं व्यावहार्यं विधत्ते सर्वं मोहे सर्वनिर्वाहिणी सा ज्ञाने जाते दग्धवस्त्रप्रतीतं पक्वे तस्मिन् स्तप्तलोहात्तवार्वत् ज्ञानिश्रेष्ठश्रेष्ठविज्ञानिवर्गे नैर्गुण्यस्थे साम्प्रतं नाथभूताः आक्रन्दं मे हन्त शृण्वन्तु सोऽयं हा हा मायावाद उत्सादमेति भ्रष्टा भाट्टा न प्रभाकृत्प्रभाभूत् त्रस्ता माहायानिकाद्याश्च यत्र दुर्गं मायावादसत्रं दिधक्षुः नोपेक्ष्यानस्तत्त्ववादाग्निजिह्वा यं यं प्रापद्भूरिचित्तप्रदेशं तस्मात्तस्मादागतेरन्तरायः प्रत्यज्ञायव्यक्तमार्येण सोऽपि प्राप्नोत्पार्श्वं हि वयं भाग्यहीनाः प्रश्नपृष्टः खण्ड्यते तेन नूनं युक्तां युक्तिं वक्ति चासावखण्ड्यां वादिव्रातं लज्जयेन्नो विशेषात् आक्षेप्तेति श्रूयते किं नु कुर्मः प्राच्यं शास्त्रं यत्सपादं तु लक्ष्यं वाक्येनैकेनाक्षिपद्धर्षतीर्थः इत्थं पान्थैर्वर्णितं शृण्वतः प्राक् युष्मान् प्रापद्दूयमानं मनो मे वेदव्यासोऽन्वेष वेदोऽनुमूर्तो दिव्यामूर्तिर्यस्य सा सुस्मितस्य तद्दष्टॄणां चेति वाणी कृपाणी नूनं मायापक्षमूलं छिनत्ति अक्लिष्टं तत्सूत्रभाष्यं बलीयो मानोपेतं काक्षतिर्नस्तथा चेत् आस्माकाः केऽप्येव मुक्त्वा विलज्जाः लज्जासिन्धौ दुःसहे मज्जयन्नः तस्य व्याप्तैः शिष्यजालैस्तु गौणैः संसत्सिन्धौ शङ्खचक्रादिभृद्भिः मा गृह्येरन्विश्वसत्त्वान्तराणि क्षेमाप्त्यैनस्तत्र नीतिं विधत्त गौणैस्तर्कैर्गौणवाक्याभिगुप्तैः गौणीं बुद्धिं वर्धयन्ते नृणां ते हंसानां नो वाग्विघातप्रवीणाः सिन्धुं भूयो वारिवर्षैरिवाब्दाः बाहुल्येन ह्येतदुक्त्वा खलु द्राक् एते विश्वं प्राप्नुवन्ति प्रकामम् अस्मिन्नस्मद्दर्शनापायकाले यद्वल्लोकापायकाले लयापः आकर्ण्येत्थं तस्य वाणीमथान्यो मानी तेषां मानिनां चित्तवेत्ता स्वानां चेतो नन्दयन्मन्दचेताः धृष्टामुच्चैर्वाचमाचष्टकष्टः तेजः शङ्कामात्रतो यद्विलीनं दिग्भीरूणां मानसं मानहीनम् एकान्तेन प्राप्ततेजो विलीनं स्थेयो यस्माद्भाति हय्यङ्गवीनम् येषां विद्या शङ्करी शङ्करीनो देवादीनां बाध्यतां साधयन्ती शौक्रीवालं लज्जयेद्देवपूज्यं तेषामेषां सन्निधौ को विषादः यद्यद्वैतं कर्कशैर्गौणतर्कैः रुद्धं साध्यं नैव भात्यस्तु तावत् षट्कर्मज्ञैर्दिव्यमन्त्रौषधाढ्यैः एतैर्गुप्तान्नो न जेता हि कश्चित् यद्यप्येवं न ह्युपेक्ष्यो विपक्षः किन्तु प्राप्तो नाधुना क्रन्दकालः अप्यद्वन्द्वस्वात्मबोधप्रतीतैः आचार्यैर्यच्छङ्क्यते शङ्कराद्यैः
पारंपर्येणागतं तत्वशास्त्रं हन्तोत्सन्नं नूतनेनेत्युदीर्य तेषां दोषावर्णनीया विदग्धैः संतो संतो वापि मध्यस्थलोके स्वाभिप्रायो ब्रह्मवत्स्यादवाच्यो मायाशक्त्या सर्वनिर्वाहसिद्धिः इत्थं नीत्या शास्त्रनीत्येव बाध्यः सर्वो लोकस्वात्मनो यः परः स्यात् ग्रामे ग्रामे वार्यता माननैषां पूर्वं पूर्वं सामपूर्वैरुपायैः संप्राप्तानां मानभंगाय कार्यं ग्रंथाकर्षाद्युद्यतैरस्मदीयैः इत्याद्येते कार्यमालोच्य काले चक्रुर्वक्राश्चक्रिभक्तप्रतीपम् योग्यामंतुं तेन्यथा स्युः कथं वा दुःखोग्राम्भस्यन्धता मिश्रसिन्धौ प्रत्याकारं वासुदेवद्विषं ते प्राज्ञं मन्यं पुण्डरीकाभिधानं वादव्याजाक्षेपकामाकुमन्त्राच्चक्रुर्यत्तं रूप्यपीठालयेमि यद्वत्सिंहं ग्रामसिंहोशुचीच्छः हंसं काको यद्वदेवैकदृष्टिः यद्वन्मायी भूरिमायुस्तरक्षुं तद्वद्विद्वद्वर्यमाह्वास्तमूढः अप्यल्पोऽसौ नह्युपेक्षां बभूवे लोलात्मेवा दक्षपक्षः पतङ्गः मध्वेनाहो दुस्तरेण स्वभावात् तेजोराजीराजितेनाग्निनेव मानैर्मान्यैर्भासमानो समानैः आक्षिप्यैनं स्वं मतं साधयित्वा प्रीत्यै विष्णोरुत्तमप्रीतितीर्थो वेदव्याख्यां वेदवेदी चकार आम्नायं ये पेठुराम्नाय पूर्वं प्राप्ता विप्रास्तत्र कौतूहलेन पर्यासीनास्तावदाचार्यवर्यं प्रेक्ष्यं प्रेक्षां चक्रिरेनेकसङ्ख्याः उक्ताङ्गेभ्यः कादिकान् व्यञ्जयन्तं तत्तन्मात्रा व्यञ्जनादौ प्रवीणम् तिस्रोऽवस्थास्तद्गुणैर्भावयन्तं देवा दृष्ट्वा ह्यस्मरन् देवदेवम् आदौ ह्रस्वत्वेन वत्सानुवृत्त्यां मात्रापादौ वर्तयन् दृश्यमानः कुर्वन्नन्याश्चाग्र्यरूपा विवृत्तिः गोविन्दश्रीरासगोविन्दभक्तः मङ्गल्याङ्गव्यक्तभावात्रिलोकीं रङ्गारूढा विस्मयं प्रापयन्ती कृष्णे वान्या मान्यविन्यासपादा रेजे माध्वी सुस्वरा वेदवाणी गाम्भीर्याद्यैर्युक्तमौदार्यकार्यैः नानानादश्लाघ्यमुच्चारणं तत् शिक्षा शिक्षा लक्षणानां हि लक्ष्यं मान्यं मन्ये धन्यबुद्धेरतुल्यम् काल्पीः क्लृप्तीर्व्यञ्जयन् छान्दसीश्च व्यक्तं शाब्दं शास्त्रमुद्भाव्य भूयः सव्याचख्यावुक्तनैरुक्तमार्गो ज्यायाञ्ज्योतिर्वेदिनां वेदमित्थम् श्रौते व्याख्योच्चारणे चारुणीते मादृग्देही वर्णयेदस्य कोनु वागीशानैर्वाग्विहङ्गेन्द्रजीवैः भूर्याश्चर्यैर्वर्णिते ये प्रणम्य छन्दःसार्थं सार्थमत्रामुनेत्थं प्रोक्तं श्रुत्वा ब्राह्मणा ब्रह्मणेव सर्वे सौम्या जिष्णुजिज्ञासयामि प्राप्य प्रोचश्चित्रकायाभिधानम् प्राज्ञः प्रज्ञः प्राज्ञया प्रज्ञयासौ हन्ता वोचन्मन्त्रवर्णाभिधेयं तत्प्रत्यर्थी प्रार्थ्यते वक्तुमेतत् प्राज्ञास्माभिः श्रोतु कामैर्भवांश्च इत्युक्तस्तैरेष विस्तारि बुद्धेः प्राप्तुं साम्यं सम्प्रवृत्तो दुरात्मा हास्योत्राभूद्वासुदेवप्रभार्थी यद्वत्पूर्वं पौण्ड्रको वासुदेवः आङ्गादेशादुत्तरं रादिशब्दं श्रुत्वा नारेत्युक्तवन्तं पदं तं व्याख्यालौल्यादैतरेयादिसूक्ते पृथ्वीदेवानिन्दनीयं निनिन्दुः शार्दूलाख्यां प्राप्य सम्भावितप्राक् लोके धूर्तो मायि गोमायुरेषः वादिद्वीपिध्वंसिनं मध्वसिंहं प्राप्तो हीत्थं शब्दशेषो बभूव कृष्णाभीष्टा शास्त्रविस्पष्टसंज्ञा या स्वीयाश्रेः पालिता सद्विजेन पद्माख्या सत्सैन्धवेनाहृतां तां
शुश्रावाग्र्यानन्दतीर्थाख्यपार्थः तूर्णं तीर्णादभ्रमार्गोऽथ सार्यः सम्प्राप्तोऽसौ गोगणैर्भीषयित्वा संयम्यान्तर्यन्त्रिकामेन हास्यं सम्प्राप्तश्रीर्निर्जितं तं जहास दुष्टात्मासौ भद्रमेकाकिनं यः क्षेप्तुं हेतुः सौख्यदाख्यं बभूव हर्यंशोऽयं तं न चक्षामभूयः तो केसन्ने सूकरं केसरीव तस्यत्रासात् पृष्ठतस्तिष्ठतोऽभूत् क्षेमापेक्षीयो जनः प्राज्जितोऽपि मध्येऽन्येषां गोततीस्तत्प्रयुक्ताः सोऽद्यज्जिष्णुः पञ्चशैर्गोविशेषैः विष्णोर्भूयशोभयद्भिः पदान्तं पारम्पर्येणैर्यमाणैरवार्यैः गोव्रातैस्तं दारयित्वा न्यगृह्णात् कञ्जाख्यानं सिन्धुपं मध्वपार्थः आस्तामास्तामेष वो विश्वमोषो रेरे मायावादिचोराद्रवेत द्रष्टा द्रष्टा निग्रहीता ध्रुवं वः प्राप्तः कालो द्राग्गुहान्तं प्रवेष्टुं तेजो विद्वच्चक्रचन्द्रस्य लीनं विध्वस्तालं वादिनक्षत्रलक्ष्मीः विश्वव्याप्तं यत्तु तद्दीप्तिमूलं युष्मत्प्रेष्ठं तन्निरस्तं तमश्च पूर्वाशामापूर्य विश्वप्रकाशी गोसन्दोहैः सप्तविद्याख्यवाहः युष्माभिः किं नैक्षिदे दीप्यतेऽसौ देवः साक्षात् सर्ववित् सर्वदीपः सर्वाधारं ब्रह्मसंज्ञं विहायो रम्याकारं शारदेन्दीवराभं सन्निर्णीतं गुण्यलं शब्दभेदैः मध्वादित्यं संश्रितं कोऽपि धत्ते विधावत विधावत त्वरितमत्रिवादासुराः अदभ्रधिषणाभिदो नरहरिर्हि जाज्वल्यते सयुक्तिनखरैः खरैः मुखरमूर्खदुःखाङ्कुरैः विदारयति दारुणप्रवचनप्रणादो प्रियान् धत्ते रूपाण्यनन्तान्यपि भुवनपतेर्यो हृदाप्येकपक्षो दक्षः सद्भ्योऽखिलेभ्योऽप्यमृतमिह ददौ केवलं यो न मात्रे पक्षिश्रेष्ठो परः सन् अमितमतिपदो सम्पदे स्यादयं वो मा दर्पं मायि सर्पा भजत भजत तास्ता गुहाद्राग्विजिह्वाः वेदव्रातसुदर्शनः परिलसत्तर्काख्यशङ्खध्वनिः बिभ्राजिष्णुपुराणसंहतिगदः श्लोकौघशार्ङ्गान्वितः सत्सूत्रेष्विहासनन्दकचणो मध्वाख्यनारायणः प्राप्तो वो निजघृक्षया द्रवत हे मायाविदेवद्विषः इति निगदति मायावादिविद्वेषवेषे शुभजननिकरे स्वारामतोऽस्मात् प्रयातः न्यवसदमरधिष्ण्ये प्राग्रवाटाभिधाने गुरुमतिरभिनन्दन् देवमानन्दमूर्तिम् इति श्रीमत्कविकुलतिलकत्रिविक्रमपण्डिताचार्यसुत श्रीनारायणपण्डिताचार्यविरचिते श्रीमध्वविजये आनन्दाङ्किते द्वादशः सर्गः